ै नमः ॐ महाभद्राय नमः ॐ महामायायै नमः ॐ वरप्रदायै नमः ॐ श्रीप्रदायै नमः ॐ पद्मनिलयायै नमः ॐ पद्माक्षै नमः ॐ पद्मवक्त्राय नमः ॐ शिवानुजाय नमः ॐ पुस्तकभृते नमः ॐ यै नमः ॐ महा ॐ विद्युन्मालायै नमः ॐ वैष्णव्यै नमः ॐ चन्द्रिकायै नमः ॐ चन्द्रवदनायै नमः ॐ चन्द्रलेखाविभूषितायै नमः ॐ सात्र्यै नमः ॐ सुरसायै नमः ॐ देव्यै नमः ॐ दिव्यालङ्कारभूषितायै नमः ॐ वाग्देव्यै नमः ॐ वसुधायै नमः ॐ तीव्रायै नमः महाभद्रायै नमः ॐ महाबलायै नमः ॐ भोगदायै नमः ॐ भारत्यै नमः ॐ ॐ जटिलायै नमः ॐ विन्ध्यवासाय नमः ॐ विन्ध्याचलविराजितायै नमः ॐ चण्डिकायै नमः ॐ वैष्णव्यै नमः ॐ ब्राह्म्यै नमः ैकसाधनायै नमः ॐ सौदामिन्यै नमः ॐ सुधामूर्त्यै नमः ॐ सुभद्राय नमः ॐ सुरपूजितायै नमः ॐ सुवासिन्यै नमः ॐ सुनासायै नमः ॐ विनिद्राय नमः ॐ पद्मलोचनायै नमः ॐ विद्यारूपायै नमः ॐ विशालाक्षै नमः ॐ ब्रह्मजायायै नमः महाफलायै नमः ॐ Namaha नमः ॐ त्रिकालज्ञाय नमः ॐ त्रिगुणाय नमः ॐ शास्त्ररूपिण्यै नमः ॐ शसुरमथिन्यै नमः ॐ शुभदायै नमः ॐ स्वरात्मिकायै नमः ॐ रक्तबीजनिहन्त्र्यै नमः ॐ चामुण्डायै नमः ॐ अम्बिकायै नमः यै नमः ॐ सर्वदेवस्तुतायै नमः ॐ सौम्यायै नमः ॐ सुरासुरनमस्कृतायै नमः ॐ काळराध्यै नमः ॐ कला सौभाग्यदायिन्यै नमः ॐ वाग्देव्यै नमः ॐ वरारोहायै नमः ॐ वाराह्यै नमः ॐ वारिजासनायै नमः वन्द्यायै नमः ॐ विद्याधरसुपूजितायै नमः ॐ श्वेदाननाय नमः ॐ नीलभुजायै नमः ॐ चतुर्वर्गफलप्रदायै नमः ॐ चतुरान साम्राज्यायै नमः ॐ रक्तमध्यायै नमः ॐ निरञ्जनाय नमः ॐ हंसासनायै नमः ॐ नीलजङ्घाय त्मिकायै नमः